स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो रुद्रनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः शुद्धोदकस्नानं समर्पयामि पञ्चामृतस्नानं कुर्यात् तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवधर्ष्वञ्जन्मयः भवानन्दमयत्वं ब्रह्ममयः कल्पयातीतः त्वं मूलाधारे कृतोऽसि नित्यं त्वं जगत्त्रयात्मकः ध्यायन्ति नित्यं त्वं ब्रह्मरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनस्वारस्यान्त्यरूपं विन्दरुत्तररूपं नादसन्धानं सकुंहितासन्धिः सैषाघाने विद्या गणकर्षिः निजगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः दुरादर्शां नित्यपश्य सर्वविघ्नैर्नबाध्यते सदर्वदस्तुतमेनते प्रपञ्चमायते सायं प्रातं प्रयञ्जानं पापो पापो भवति मुदाकरात् मोदकं सदा विमुक्तिसाधकम् मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विला